महातन्त्रा महामन्त्रा महायन्त्रा महासना महायागक्रमाराध्या महाभैरवपूजिता महेश्वर महाकल्प महाताण्डव साक्षिणी महाकामेश महिषी महात्रिपुरसुन्दरी चतुष्षष्ट्युपचारार्या चतुष्षष्टि कलामयी महाचतुष्षष्टिकोटि योगिनी गणसेविता मनुविद्या चन्द्रविद्या चन्द्रमण्डलमध्यका चारुरूपा चारुहासा चारुचन्द्रकलाधरा चराचर जगन्नाथा चक्रराजनिकेतना पार्वती पद्मनयना पद्मरागः समप्रभा पञ्चप्रेतासनासीना पञ्चब्रह्मस्वरूपिणी चिन्मयी परमानन्दा विज्ञानघनरूपिणी ध्यानध्यातृध्येयरूपा धर्मा धर्मविवर्जिता विश्वरूपा जागरिणी स्वपन्ती तैजसात्मिका सुप्ता प्रज्ञात्मिका दुर्या सर्वावस्था विवर्जिता सृष्टिकर्त्री ब्रह्मरूपा गोपत्री गोविन्दरूपिणी संहारिणी रुद्ररूपा तीरोदानकरीश्वरी सदाशिवानुग्रहरता पञ्चकृत्या परायणा भानुमद्भानुमध्यस्थ भैरवी भगमालिनी पद्मासना भगवती पद्मनाभ सहोदरी उन्मेष निमिषोत्पन्न विपन्न भुवनावली सहस्रशीर्षवदना सहस्राक्षी सहस्रपात् आब्रह्मकीटजननी वर्णाश्रमविधायिनी निजाज्ञारूपनिगमा पुण्या पुण्यफलप्रदा श्रुतिसीमन्त सिन्धूरी कृतपादाब्जधूलिका सकलागमसन्दोह शुक्तिसम्पुटमौक्तिका पुरुषार्थप्रदा पूर्णा भोगिनी भुवनेश्वरी अम्बिकानादिनिधना हरिब्रह्मेन्द्र सेविता नारायणी नादरूपा नामरूपा विवर्जिता ह्रीङ्कारी ह्रीङ्कमती हृदया हेयोपादेयवर्जिता राजराजार्चिता राज्ञी रम्या राजीवलोचना रञ्जनी रमणी रस्या रनत्किङ्किणि मेखला रमा राकेन्दुवदना रतिरूपा रतिप्रिया रक्षाकरी राक्षसदनी रामा रमणलम्पटा काम्या काम्यकलारूपा कदम्ब कुसुमप्रिया कल्याणी जगती कन्दा करुणारससागरा कलावती कलालापा कान्ता कादम्बरी प्रिया वरदा वामनयना वारुणी मदविह्वला विश्वाधिका वेदवेद्या विन्ध्याचलनिवासिनी विधात्री वेदजननी विष्णुमाया विलासिनी क्षेत्रस्वरूपा क्षेत्रक्षी क्षेत्रक्षेत्रज्ञपालिनी क्षयवृद्धिर्विनिर्मुक्ता क्षेत्रपालसमर्चिता विजया विमला वन्द्या वन्दारूजनवत्सला वाग्वाधिनी वामकेशी वह्निमण्डलवासिनी भक्तिमत्कल्पलतिका पशुपाशविमोचनी संहृता शेषपाषाण्डा सदाचारप्रवर्तिका तापत्रयाग्निसन्दप्त समाहलादनचन्द्रिका तरुणी तापसाराध्य तनुमध्यातमोपहा चितिस्तत्पदलक्ष्यार्थ्या चिदेकरसरूपिणी स्वात्मानन्दलवीभूत ब्रह्मद्यानन्दसन्तति परा प्रत्यक्चितिरूपा पश्यन्ती परदेवता मध्यमा वैखरी रूपा भक्तमानसहंसिका कामेश्वर प्राणनाडी कृतज्ञा कामपूजिता शृङ्गाररससम्पूर्ण जया जालन्धरस्थिता उड्यानपीठनिलया बिन्दुमण्डलवासिनी रहोयागक्रमाराध्या रहस्तर्पणतर्पिता सत्यप्रसादिनी विश्वसाक्षिणी साक्षवर्जिता षडङ्गदेवता युक्ता षाड्गुण्यपरिपूरिता नित्यक्लिन्ना निरुपमा निर्वाणसुखदायिनी नित्या षोडशिका रूपा श्रीकण्ठार्धशरीरिणी प्रभावती प्रभारूपा प्रसिद्धा परमेश्वरी मूलप्रकृतिरव्यक्ता व्यक्ता व्यक्तस्वरूपिणी व्यापिनी विविधाकारा विद्या विद्यास्वरूपिणी महाकामेश नयना कुमुदाह्लादकौमुदी भक्तहार्ततमोपेद भानुमद्भानुसन्तति शिवद्युति शिवाराध्या शिवमूर्ति शिवङ्करी शिवप्रिया शिवपरा शिष्टेष्टा शिष्टपूजिता। अप्रमेया स्वप्रकाशा मनोवाचामगोचरा। छिचिशक्तिश्चेतना रूपा जडशक्तिर्जडात्मिका। गायत्री व्याहृति सन्ध्या द्विजवृन्दनिवेशिता। तत्त्वासना तत्त्वमयी पञ्चकोशान्तरस्थिता। निस्सिंह महिमा नित्य यौवना मदशालिनी। मददुर्नितरक्ताक्षी मदपाटलगण्डभू। चन्द्रनदवदिग्धाङ्गी चाम्पेयकुसुमप्रिया। कुशला कोमलाकारा कुरुकुल्ला कुलेश्वरी। कुलकुण्डालया कौलमार्गतत्परसेविता। कुमारगणनाथाम्बा तुष्टिपुष्टिर्मतिधृति। शान्ति स्वस्तिमती कान्तिर्नन्दिनी विघ्ननाशिनी। तेजोवती त्रिनयना लोलाक्षी कामरूपिणी। मालिनी हंसिनी माता मलयाचलवासिनी। सुमुखी नलिनी शुभ्रू शोभना सुरनायिका। कालकण्ठी कान्तिमती क्षोभिणी सूक्ष्मरूपिणी। वज्रेश्वरी वामदेवी वयोवस्था विवर्जिता। सिद्धेश्वरी सिद्धविद्या सिद्धमाता यशस्विनी। विशुद्धि चक्रनिलया रक्तवर्णा त्रिलोचना। खट्वाङ्गादि प्रहरणा वदनैकसमन्विता। पायसान प्रिया त्वक्स्था पशुलोकभयङ्करी। अमृतादि महाशक्ति संवृदा डागिनीश्वरी। अनाहताब्जनिलया श्यामा भावदनद्वया। दंष्ट्रोज्ज्वलाक्षमालादि धरा रुधिर संस्थिता। कालरात्र्यादिशक्त्यौधवृता स्निग्धौदनप्रिया। महावीरेन्द्र वरदा राकिन्यम्बा स्वरूपिणी। मणिपूराब्जनिलया वदनत्रय संयुता। वज्रादिकायुधोपेता डामर्याधिभिरावृता। रक्तवर्णा मांसनिष्ठा गूढानप्रीतमानसा। समस्त भक्त सुखदा लाकिन्यम्बा स्वरूपिणी। स्वादिष्टानाम्बुजगता चतुर्वक्त्र मनोहरा। शूलाद्यायुध सम्पन्ना पीतवर्णातिगर्विता। मेधोनिष्ठा मधुप्रीता बन्धिन्यादि समन्विता। तदन्यासक्त हृदया कागिनी रूपधारिणी। मूलाधारा भुजारूढा पञ्चवक्त्रास्ति संस्थिता। अङ्कुशादिप्रहरणा वरदान्दी निषेविता। मुद्गौतनासक्तचित्ता साकिन्यम्बा स्वरूपिणी। आज्ञाचक्राब्जनिलया शुक्लवर्णा षडानना। मज्जा संस्था हंसवती मुख्यशक्ति समन्विता। हरिद्रानैकरसिका हाकिनी रूपधारिणी। सहस्रदल पद्मस्था सर्ववर्णोपशोभिता। सर्वायुधधरा शुक्ल संस्थिता सर्वतोमुखी। सम्बोधन प्रीतचित्ता याकिन्यम्बा स्वरूपिणी। स्वाहा स्वधार्मति मेधा श्रुतिस्मृतिरनुत्तमा। पुण्यकीर्तिः पुण्यलभ्या पुण्यश्रवणकीर्तना। पुलोमजार्चिता बन्धमोचिनी बर्बरालका। विमर्शरूपिणी विद्या विद्यादि जगत्प्रसू। सर्वव्याधिप्रशमनी सर्वमृत्युनिवारिणी। अग्रगण्या चिन्तरूपा कलिकल्मषनाशिनी। कात्यायनी कालहन्त्री कमलाक्ष निषेविता। ताम्बूलपूरितमुखी ताडिमी कुसुमप्रभा। मृगाक्षी मोहिनी मुख्या मृडानी मित्ररूपिणी। नित्यतृप्ता भक्तिनिधिर्नियन्त्री निखिलेश्वरी। मैत्र्यादिवासना लभ्या महाप्रलयसाक्षिणी। पराशक्ति परानिष्ठा प्रज्ञानगणरूपिणी। माद्वीपानालसा मद्दा मातृका वर्णरूपिणी।